केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, विक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, श्रीराय नमः, पद्मनाभाय नमः, दामोदराय नमः, गोविन्दाय नमः, अरुणाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोषाय नमः, नारायणाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। काल पर्यंत कृतो कायिको वाचिको मानसिको सांसर्गिको स्पृष्ट अस्पृष्ट भुक्त अभुक्त जाती ध्वंसकर प्रकीर्णक पातकाना निरास पूर्वक कृच्छ्र कृच्छ्र त्रय आत्मक प्रायश्चित्तीय द्रव्य दानं तथा च बोडगेश्वर देवता नूतन मशाल प्रदानं कर्मणि कर्म अर्हता अर्हता सिद्ध्यर्थं पंचगव्य प्राशनं करिष्ये। अशें एक पळय उदीक घेवपाचें, समज त्या तांबडांचो करिष्ये। श्रीं परमात्मने नमः इति प्राश्य। पाटान दवर पाय काय उदी पडली दवर, जरा क्रॉस ठेव। हां, असं टेकून ठेव। मधल्या सायडीक राव मातशें फोटोग्राफर। आता मातशें मदले सगळे मातशें सायडीक राव। मातशें भायर या। समीर मातशें।